शुक्लाम्बरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये। गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः, गुरुः साक्षात् परं ब्रह्म तस्मै श्रीगुरवे नमः। सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके, शरण्ये त्र्यम्बिके देवी नारायणी नमोऽस्तुते। बध्नीमो वयम् अञ्जलिं प्रतिदिनं बन्धच्छिदे देहिनां, कन्दर्पागमतन्त्रमूलगुरवे कल्याणकेणी भुवे। कामाक्ष्या घनसारपुञ्जरजसे कामद्रुहश्चक्षुषां, मन्दारस्तबकप्रभामदमुषे मन्दस्मितज्योतिषे। सद्रीचे नवमल्लिकासु मनसां नासाग्रमुक्तामणेः, आचार्याय मृणालकाण्डमहसां नैसर्गिकाय द्विषे। स्वर्धन्यासः युध्वने हिमरुचेः अर्धासनाध्यासिने, कामाक्ष्याः स्मितमञ्जरीधवलिमा अद्वैताय तस्मै नमः। कर्पूरद्युतिचातुरीम् अतितराम् अल्पीयसीं कुर्वती, दौर्भाग्योदयमेव संविदधति दौशाकरीणां त्विषां। क्षुल्लानेव मनोज्ञमल्लिनिकरान् फुल्लानपि व्यञ्जति, कामाक्ष्या मृदुलस्मितां सुलहरी कामप्रसूरस्तु मे। यापीनस्तनमण्डलोपरिलसद् कर्पूरलेपायते, या नीले क्षणरात्रिकान्तिततिषु ज्योत्स्ना प्ररोहायते, या सौन्दर्यधुनीतरङ्गततिषु व्यालोलहंसायते। कामाक्ष्याः शिशिरीकरोतु हृदयं सा मे स्मितप्राचुरी। येषां गच्छति पूर्वपक्षसरणिं कौमुद्वतस्वेतिमा, येषां सन्ततम् आरुरुक्षति तुला कक्ष्यां शरच्चन्द्रमाः। येषाम् इच्छति कम्बुरपि असुलभाम् अन्ते वसत्प्रक्रियां, कामाक्ष्या ममतां हरन्तु ममते हासत्विषाम् अङ्कुराः। आशासीमसु सन्ततं विदधति नैशाकरीं व्याक्रियां, कास्यानाम् अभिमानभङ्गकलना कौसल्यम् आबिभ्रति। ईशानेन विलोकिता सकुतुकं कामाक्षि ते कल्मष, क्लेशा अपायकरी च कास्ति लहरी मन्दस्मितज्योतिषाम्। आरूढस्य समुन्नतस्तनतटी साम्राज्यसिंहासनं, कन्दर्पस्य विभोर्जगत्त्रयजया प्राकट्यमुद्रानिधेः। यस्याश्चामरचातुरीं कलयते रश्मिच्छटा चञ्चला, सा मन्दस्मितमञ्जरी भवतु नः कामाय कामाक्षि ते। शम्भोर्या परिरम्भसम्भ्रमविधौ नैर्मल्यसीमानिधिः, गैर्वाणीव तरङ्गिणीकृत मृदुस्यन्दां कलिन्दात्मजां। कल्माषीकुरुते कळङ्कसुषमां कण्ठस्थलीचुम्बिनीं, कामाक्ष्याः स्मितकन्दली भवतु नः कल्याणसन्दोहिनी। जेतुं हारलतामिव स्तनतटीं सञ्जग्मुषीं सन्ततं, गन्तुं निर्मलतामिव द्विगुणितां मग्ना कृपास्रोतसी। लब्धुं विस्मयनीयताम् इव हरं रागाकुलं कुर्वती, मञ्जुस्ते स्मितमञ्जरी भवभयं मथ्नातु कामाक्षि मे। श्वेतापि प्रकटं निशाकररुचां मालिन्यम् आतन्वती, सीतापि स्मरपावकं पशुपतेः सन्धुक्षयन्ति सदा। स्वाभाव्यात् अधराश्रितापि नमताम् उच्चैर्दिशन्ति गतिं, कामाक्षि स्फुटम् अन्तरा स्फुरतु नः त्वन्मन्दहासप्रभा।
वक्त्रश्रीसरसी जले तरलित भ्रूवल्लिकल्लोलिते काళीं नादधती कटाक्षजनुषा माधुव्रतीं व्यापृतिं निर्निद्रामलपुण्डरीककुहना पाण्डित्यम् आबिभ्रती कामाक्ष्याः स्मितचातुरी मम मनः कातर्यम् उन्मूलयेत् नित्यं बाधितबन्धुजीवम् अधरं मैत्रीजुषं पल्लवैः शुद्धस्य द्विजमण्डलस्य च तिरस्कर्तारम् अप्याश्रिता या वै मल्यवती सदैव नमतां चेतः पुनीतेतरां कामाक्ष्या हृदयं प्रसादयतु मे सामं दहासप्रभा द्रुह्यन्ती तमसे मुहुः कुमुदिनी साहाय्यम् आबिभ्रती यान्ति चन्द्रकिशोरशेखरवपुः सौधाङ्गणे प्रेङ्खणं ज्ञानाम्भोनिधिवीचिकां सुमनसां कूलङ्कषां कुर्वती कामाक्ष्याः स्मितकौमुदी हरतु मे संसारतापोदयम् काश्मीरद्रवधातुकर्दमरुचा कल्माषतां बिभ्रती हंसौघैरिव कुर्वती परिचितिं हारीकृतैर्मौक्तिकैः वक्षोजन्मतुषारशैलकटके सञ्चारम् आतन्वती कामाक्ष्या मृदुलस्मितद्युतिमयी भागीरथी भासते तम्बोर्वंशपरम्परा इव कृपा सन्तानवल्ली भुवः सम्फुल्लास्तबका इव प्रसृमरा मूर्तः प्रसादा इव वाक्पीयूषकणा इव त्रिपथगा पर्यायभेदा इव भ्राजन्ते तव मन्दहासकिरणाः काञ्चीपुरी नायिके वक्षोजे घनसारपत्ररचना भङ्गी सपत्नायिता कण्ठे मौक्तिकहारयस्ति किरणा व्यापारमुद्रायिता ओष्ठश्रीनिकुरुम्बपल्लवपुटे प्रेङ्खत्प्रसूनायिता कामाक्षि स्फुरतां मदीयहृदये त्वन्मन्दहासप्रभा येषां बिन्दुरिवोपरि प्रचलितः नासाग्रमुक्ता मणिः येषां दीन इवाधिकण्ठमयते हारः करालम्बनं येषां बन्धुरिवोस्थयोररुणिमा धत्ते स्वयं रञ्जनं कामाक्ष्याः प्रभवन्तु ते मम शिव उल्लासाय हासाङ्कुराः या जाड्याम्बुनिधिं क्षिणोति भजतां वैरायते कैरवैः नित्यं या नियमेन याचयत ते कर्तुं त्रिनेत्रोत्सवं बिम्बं चान्द्रमसं च वंचयति या गर्वेण सा तादृशी कामाक्षि स्मितमञ्जरी तव कथं ज्योत्स्नेत्स्यसौ कीर्त्यते आरूढारभसात् पुरः पुररिपोः आश्लेषणोपक्रमे याते मातरुपैति दिव्यतटिनी शङ्काकरी तत्क्षणम् ओष्ठौ वेपयति भ्रुवौ कुटिलयति आनम्रयत्याननं तां वन्दे मृदुहासपूरसुषमाम् एकाम्रनाथ प्रिये वक्त्रेन्दोस्तव चन्द्रिका स्मितततिर्वल्गुस्फुरन्ति सतां स्याच्चेद्युक्तमिदं चकोरमनसां कामाक्षि कौतूहलम् एतच्चित्रम् अहर्निशं यदधिकाम् एषा रुचिं गाहते बिम्बोष्ठद्युमणिप्रभा स्वपि च यद् बिम्बोकम् आलम्बते सादृश्यं कलशाम्बुधेर्वहति यद् कामाक्षि मन्दस्मितं शोभाम् ओष्ठरुचाम्बविद्रुमभवाम् एतद्भिदां ब्रूमहे एकस्माद् उदितं पुरा किल पपौ सर्वः पुराणः पुमान् एतन्मध्यसमुद्भवं रसयते माधुर्यरूपं रसम् उत्तुङ्गस्तनकुम्भशैलकटके विस्तारिकस्तूरिका
पत्रश्रीजुषि चञ्चलाः स्मितरुचः कामाक्षि ते कोमलाः सन्ध्यादीधितिरञ्जिता इव मुहुः सान्द्रा अधरज्योतिषा व्यालोला अमलसारदाभ्रसकल व्यापारम् आतन्वते क्षीरं दूरत एव तिष्ठतु कथं वैमल्यमात्राद् इदं मातस्ते सह पाठवीथिमयतां मन्दस्मितैर्मञ्जुळैः किं चेयं तु भिदास्ति दोहनवशात् एकं तु संजायते कामाक्षि स्वयम् अर्थितं प्रणमताम् अन्यत्तु दोदुह्यते कर्पूरैरमृतैर्जगज्जननि ते कामाक्षि चन्द्रातपैः मुक्ताहारगुणैर्मृणालवलयैः मुग्धस्मितश्रीरियं श्रीकाञ्चीपुरनायिके समतया संस्तूयते सज्जनैः तत्तादृङ् मम तापशान्तिविधये किं देवि मन्दायते मध्ये गर्भितमञ्जुवाक्यलहरी माध्वीझरी शीतला मन्दारस्तबकायते जननि ते मन्दस्मितां सुच्छटा यस्यावर्धयितुं मुहुर्विकसनं कामाक्षि कामद्रुहः वल्गुर्वीक्षणविभ्रमव्यतिकरः वासन्तमासायते बिम्बोष्ठज्युतिपुञ्जरञ्जितरुचिः त्वन्मन्दहासच्छटा कल्याणं गिरिसार्वभौमतनये कल्लोलयत्वासु मे फुल्लन्मल्लिपिनद्दहल्लकमयी मालेवयापेशला श्रीकाञ्चीश्वरि मारमर्दितुः पुरो मध्ये मुहुर्लम्बते बिभ्राणा शरदभ्रविभ्रमदशां विद्योतमानाप्यसौ कामाक्षी स्मितमञ्जरी किरति ते कारुण्यधारारसम् आश्चर्यं शिशिरीकरोति जगतीम् आलोक्य च एनाम् अहो कामं खेलति नीलकण्ठहृदयं कौतूहल आन्दोलितम् प्रेङ्खत्प्रौढकटाक्षकुञ्जकुहरेषु अत्यच्छगुच्छायितं वक्त्रेन्दुच्छविसिन्धुवीचिनिचये फेनप्रतानायितं नैरन्तर्यविजृम्भितस्तनतटे नैचोळपट्टायितं कालुष्यं कबलीकरोतु मम ते कामाक्षि मन्दस्मितं पीयूषं तव मन्थरस्मितमिति व्यर्थैव सा अपप्रथा कामाक्षि ध्रुवम् ईदृशं यदि भवेत् एतत् कथं वा शिवे मन्दारस्य कथालवं न सहते मथ्नाति मन्दाकिनीम् इन्दुं निन्दति कीर्तिते अपि कलसी पाथोधिम् ईर्ष्यायते विश्वेषां नयनोत्सवं वितनुतां विद्योततां चन्द्रमा विख्यातो मदनान्तकेन मुकुटी मध्ये च सम्मान्यताम् आह किं जातम् अनेन हाससुषमाम् आलोक्य कामाक्षि ते कालङ्कीम् अवलम्बते खलु दशां कल्माषहीनोऽप्यसौ चेतः शीतलयं तु नः पशुपतेः आनन्दजीवातवः नम्राणां नयनाध्वसीमसु शरच्चन्द्रातपोपक्रमाः संसाराख्यसरोरुहाकर खलीकारे तुषारोत्कराः कामाक्षि स्मर कीर्तिबीजनिकराः त्वन्मन्दहासाङ्कुराः कर्मौघाख्यतमः कचाकचिकरान् कामाक्षि संचिन्तये त्वन्मन्दस्मितरोचिषां त्रिभुवन क्षेमं करान् अङ्कुरान् एवक्त्रं शिशिरश्रियो विकसितं चन्द्रातपाम्भोरुहत् वेषोद्घोषणचातुरीमिव तिरस्कर्तुं परिष्कुर्वते कुर्युर्नः कुलशैलराजतनये कूलङ्कषं मङ्गलं कुन्दस्पर्धनचुञ्चुवस्तव शिवे मन्दस्मितप्रक्रमाः एकामाक्षि समस्तसाक्षिनयनं सन्तोषयन्ति ईश्वरं कर्पूरप्रकरा इव प्रसृमराः पुंसाम् असाधारणाः
कम्रेण स्नपयस्व कर्मकुहना चोरेण मारा आगम व्याख्याशिक्षणदीक्षितेन विदुषाम् अक्षीणलक्ष्मीपुषा कामाक्षि स्मितकन्दलेन कलुष स्फोटक्रिया चुञ्चुना कारुण्या अमृतवीचिका विहरण प्राचुर्यधुर्येण मां त्वन्मन्दस्मितकन्दलस्य नियतं कामाक्षि शङ्कामहे बिम्बः कश्चन नूतनः प्रचलितः नैशाकरः श्रीकरः किं च क्षीरपयोनिधिः प्रतिनिधिः स्वर्वाहिनी वीचिका बिब्बो कोऽपि विडम्ब एव कुहना मल्लीमतल्लीरुचः दुष्कर्मार्कनिसर्गकर्कशम् अहः सम्पर्कतप्तं मिलत् पंकं शङ्करवल्लभे मम मनः काञ्चीपुरा अलङ्क्रिये अम्बत्वन्मृदुलस्मिता अमृतरसे मन्त्वा विधूय व्यथाम् आनन्दोदयसौधशृङ्गपदवीम् आरोढुम् आकाङ्क्षति नम्राणां नगराजशेखरसुते नाक आलयानां पुरः कामाक्षि त्वरया विपत्प्रशमने कारुण्यधाराः किरन् आगच्छन्तम् अनुग्रहं प्रकटयन् आनन्दबीजानि ते नासीरे मृदुहास एव तनुते नाथे सुधाशीतलः कामाक्षि प्रथमानविभ्रमनिधिः कन्दर्पदर्पप्रसोः मुग्धस्ते मृदुहास एव गिरिजे मुष्णातु मे किल्बिषं यं द्रष्टुं विहिते करग्रहउमे शम्भुस्त्रपा आमीलितं स्वैरं कारयति स्म ताण्डवविनोद आनन्दिना तण्डुना क्षुण्णं केनचिदेव धीरमनसा कुत्रापि नानाजनैः कर्मग्रन्थिनियन्त्रितैरसुगमं कामाक्षि सामान्यतः मुग्धैर्द्रष्टुम् अशक्यमेव मनसा मूढस्य मे मौक्तिकं मार्गं दर्शयतु प्रदीप इव ते मन्दस्मितश्रीरियम् ज्योत्स्ना कान्तिभिरेव निर्मलतरं नैशाकरं मण्डलं हंसैरेव शरद्विलाससमये व्याकोचम् अम्भोरुहं स्वच्छैरेव विकस्वरैरुडुगणैः कामाक्षिबिम्बं दिवः पुण्यैरेव मृदुस्मृतैः तव मुखं पुष्णाति शोभाभरम् मानग्रन्थिविधुं तुदेन रभसाद् आस्वाद्यमानेन व प्रेमाडम्बरपूर्णिमाहिमकरे कामाक्षि ते तत्क्षणम् आलोक्य स्मितचन्द्रिकां पुनरिमाम् उन्मीलनं जग्मुषीं चेतः शीलयते चकोरचरितं चन्द्रार्थचूडामणेः कामाक्षि स्मितमञ्जरीं तव भजे यस्यास्त्विषाम् अङ्कुरान् आपीनस्तनपानलालसतया निःशङ्कम् अङ्केशयः ऊर्ध्वं वीक्ष विकर्षति प्रसृमरान् उद्दामया सुण्डया सूनुस्ते बिसशङ्कया सुकुहना दन्तावलग्रामणीः गाढा आश्लेषविमर्दसम्भ्रमवशाद् उद्दाममुक्ता गुण प्रालम्बे कुचकुम्भयोर्विगलिते दक्षद्विषो वक्षसि या सख्येन पिनह्यति प्रचुरया भासा तदीयां दशां सा मे खेलतु कामकोटिहृदये सान्द्रस्मितां सुच्छटा मन्दारे तव मन्थरस्मितरुचां मात्सर्यम् आलोक्यते कामाक्षि स्मरशासने च नियतः रागोदयो लक्ष्यते चान्द्रीषु द्युतिमञ्जरीषु च महान् द्वेषाङ्कुरो दृश्यते शुद्धानां कथम् ईदृशी गिरिसुते अति शुद्धा दशा कथ्यताम्
पीयूषं खलु पीयते सुरजनैः दुग्धाम्बुधिर्मथ्यते माहेशैश्च जटाकलापनिगडैः मन्दाकिनी नह्यते सीतांशुः परिभूयते च तमसा तस्मादनेतादृशी कामाक्षि स्मितमञ्जरी तव वचः वैदग्ध्यम् उल्लङ्घते आशङ्के तव मन्दहासलहरीम् अन्यादृशीं चन्द्रिकाम् एकां रेशकुटुम्बिनी प्रतिपदं यस्याः प्रभासङ्गमे वक्षोजाम्बुरुहेन तेन रचयितः वक्षोजाम्बुरुहेन ते रचयतः काञ्चिद्दशां कौट्मलीम् आस्याम्भोरुहम् अम्ब किञ्च शनकैः आलम्बते फुल्लताम् आस्तीर्णा अधरकान्तिपल्लवचये पातं मुहुर्जग्मुषी मारद्रोहिणि कन्दलत्स्मरसर ज्वालावळीर्व्यञ्जति निन्दन्ति घनसारहारवलय ज्योत्स्ना मृणालानि ते कामाक्षि स्मितचातुरी विरहिणी रीतिं जगाहेतराम् सूर्या आलोकविधौ विकासम् अधिकं यान्ति हरन्ति तमः सन्दोहं नमतां निजस्मरणतः दोषाकरद्वेषिणी निर्यान्ति वदनारविन्दकुहरात् निर्धूतजाड्यान् नृणां श्रीकामाक्षि तव स्मितद्युतिमयी चित्रीयते चन्द्रिका कुण्ठीकुर्युरमीकुबोधघटनाम् अस्मन्मनोमाथिनीं श्रीकामाक्षि शिवङ्कराः तव शिवे श्रीमन्दहासाङ्कुराः ये तन्वन्ति निरन्तरं तरुणिमा स्तम्भेरमग्रामणी कुम्भद्वन्द्वविडम्बिनी स्तनतटे मुक्ता कुथा आडम्बरम् प्रेङ्खन्तः शरदम्बुदा इव शनैः प्रेमानिलैः प्रेरिताः मज्जन्तो मदनारिकण्ठसुषमा सिन्धौ मुहुर्मन्थरं श्रीकामाक्षि तव स्मितांशुनिकराः श्यामायमानश्रियः नीलाम्भोधरनैपुणीं ततैतः निर्निद्रयन्त्यं जसा व्यापारं चतुराननैकविहृतौ व्याकुर्वती रुद्राक्षग्रहणं महेशि सततं वागूर्मिकल्लोलिता उत्फुल्लं धवलारविन्दम् अधरीकृत्य स्फुरन्ती सदा श्रीकामाक्षि सरस्वती विजयते त्वन्मन्दहासप्रभा कर्पूरद्युतितस्करेण महसा कल्माशयति आननं श्रीकाञ्चीपुरनायिके पतिरिव श्रीमन्दहासोऽपि ते आलिङ्गति अतिपीवरां स्तनतटीं बिम्बाधरं चुम्बति प्रौढं रागभरं यनक्ति मनसः धैर्यं धुनीतेतरां वैसद्येन च विश्वतापहरण क्रीडापटीयस्तया पाण्डित्येन पचेलिमेन जगतां नेत्रोत्सवोत्पादने कामाक्षि स्मितकन्दलैः तव तुलाम् आरोढुम् उद्योगिनी ज्योत्स्नासौ जलराशिपोषणतया दूष्यां प्रपन्ना दशां लावण्याम्बुजिनी मृणालवलयैः शृङ्गारगन्धद्विप ग्रामण्यः श्रुतिचामरैः तरुणिमा स्वाराज्यतेजोङ्कुरैः आनन्द अमृतसिन्धुवीचिपृशतैः आस्याब्जहंसैस्तव श्रीकामाक्षि मथानमन्दहसितैः मत्कं मनं कल्मषम् उत्तुङ्गस्तनमण्डली परिचलन् माणिक्यहारच्छटा चञ्चत्सोणिमपुञ्जमध्यसरणिं मातः परिष्कुर्वती या वैदग्ध्यम् उपैति शङ्करजटा कान्तारवाटी पतत् स्वर्वापी पयसः स्मितद्युतिरसौ कामाक्षि ते मञ्जुळा
सन्नामैकजुषा जनेन सुलभं संसूचयन्ती शनैः उत्तुङ्गस्य चिराद् अनुग्रहतरः उत्पत्स्यमानं फलं प्राथम्येन विकस्वरा कुसुमवद् प्रागल्भ्यम् अभ्येयुषी कामाक्षि स्मितचातुरी तव मम क्षेमं करी कल्पतां धानुष्काग्रसरस्य लोलकुटिल भ्रूलेखया बिभ्रतः लीलालोकशिलीमुखं नववयः साम्राज्यलक्ष्मीपुषः जेतुं मन्मथमर्दिनं जननिते कामाक्षिहासः स्वयं वल्गुर्विभ्रमभूभृतो वितनुते सेनापतिप्रक्रियां यन्नाकम्पतकालकूटकबळीकारे चुचुम्बेन यद् ग्लान्या चक्षुषिरूषिता अनलसिखे रुद्रस्य तत् तादृशं चेतो यत्प्रसभं स्मरज्वरशिखि ज्वालेन लेलिह्यते तत्कामाक्षि तव स्मितां सुकलिका हेलाभवं प्राभवम् संभिन्नेव सुपर्वलोकतटिनी वीचीचयैर्यामुनैः सम्मिश्रेव शशाङ्कदीप्तिलहरी नीलैर्महानीरदैः कामाक्षि स्फुरिता तव स्मितरुचिः कालाञ्जनस्पर्धिना काळिम्ना कचरोचिषां व्यतिकरे काञ्चिद्दशाम् अश्नुते जानीमो जगदीश्वर प्रणयिनी त्वन्मन्दहासप्रभां श्रीकामाक्षि सरोजिनीम् अभिनवाम् एषा यतः सर्वदा आस्येन्दोरवलोकने पशुपतेः अभ्येति सम्फुल्लतां तन्द्रालुस्तत् अभावयेव तनुते तद्वैपरीत्यक्रमं यान्ति लोहितिमानम् अभ्रतटिनी धातुच्छटाकर्दमैः भान्ति बालगभस्तिमालिकिरणैः मेघावळी शारदी बिम्बोष्ठज्युतिपुञ्जचुम्बनकला सोणायमानेन ते कामाक्षि स्मितरोचिषा समदशाम् आरोढुम् आकाङ्क्षते श्रीकामाक्षि मुखेन्दुभूषणम् इदं मन्दस्मितं तावकं नेत्रानन्दकरं तथा हिमकरः गच्छेत् यथा तिग्मतां शीतं देवि तथा यथा हिमजलं सन्तापमुद्रास्पदं श्वेतं किं च तथा यथा मलिनतां धत्ते च मुक्तामणिः त्वन्मन्दस्मितमञ्जरीं प्रसृमरां कामाक्षि चन्द्रातपं सन्तः सन्ततम् आमनन्ति अमलता तल्लक्षणं लक्ष्यते अस्माकं न धुनोति तापकम् अधिकं धूनोति न अभ्यन्तरं ध्वान्तं तत्खलु दुःखिनो वयम् इदं केनेति नो विद्महे नम्रस्य प्रणयप्ररूढकलहद् छेदाय पादाब्जयोः मन्दं चन्द्रकिशोरशेखरमणेः कामाक्षिरागेण ते बन्धूकप्रसवश्रियं जितवतः बंहीयसीं तादृशीं बिम्बोष्ठस्य रुचिं निरस्य हसित ज्योत्स्नावयस्यायते मुक्तानां परिमोचनं विदधतः तत्प्रीतिनिष्पादिनी भूयो दूरत एव धूतमरुतः तत्पालनं तन्वती उद्भूतस्य जलान्तरादविरतं तद्दूरतां जग्मुषी कामाक्षि स्मितमञ्जरी तव कथं कम्बोस्तुलाम् अश्नुते श्रीकामाक्षि तव स्मितद्युतिझरी वैदग्ध्यलीलायितं पश्यन्तोऽपि निरन्तरं सुविमलं मन्या जगन्मण्डले लोकं हासयितुं किमर्थम् अनिशं प्राकाश्यम् आतन्वते मन्दाक्षं विरहय्य मङ्गलतरं मन्दारचन्द्रादयः क्षीराब्धेरपि शैलराजतनये त्वन्मन्दहासस्य च
श्रीकामाक्षिवलक्षिमोदयनिधेः किञ्चिद्भिदां ब्रूमहे एकस्मै पुरुषाय देवि सददौ लक्ष्मीं कदाचित् पुरा सर्वेभ्योऽपि ददात्यसौ तु सततं लक्ष्मीं च वागीश्वरीं श्रीकाञ्चीपुररत्नदीपकलिके तान्येव मेनात्मजे चाकोराणि कुलानि देवि सुतरां धन्यानि मन्यामहे कम्पातीरकुटुम्बचङ्क्रमकला चुञ्चूनि चञ्चूपुटैः नित्यं यानि तव स्मितेन्दुमहसाम् आस्वादम् आतन्वते शैत्यप्रक्रमम् आश्रितोऽपि नमतां जाड्यप्रथां धूनयन् नैर्मल्यं परमं गतोऽपि गिरिशं रागाकुलं चारयन् लीलालापपुरःसरोऽपि सततं वाचं यमान् प्रीणयन् कामाक्षि स्मितरोचिषां तव समुल्लासः कथं वर्ण्यते श्रोणी चञ्चलमेखलामुखरितं लीलागतं मन्थरं भ्रूवल्लीचलनं कटाक्षवलनं मन्दाक्षवीक्षाचनं यद्वैदग्ध्यमुखेन मन्मथरिपुं सम्मोहयन्त्यञ्जसा श्रीकामाक्षि तव स्मिताय सततं तस्मै नमस्कुर्महे श्रीकामाक्षि मनोज्ञमन्दहसिता ज्योतिष्प्ररोहे तव स्फीतस्वेतिमसार्वभौमसरणी प्रागल्भ्यम् अभ्येयुषी चन्द्रोऽयं युवराजतां कलयते चेटीधुरं चन्द्रिका शुद्धा सा च सुधाझरी सहचरी साधर्म्यम् आलम्बते ज्योत्स्ना किं तनुते फलं तनुमताम् औष्ण्यप्रशान्तिं विना त्वन्मन्दस्मितरोचिषा तनुमतां कामाक्षिरोचिष्णुना सन्तापो विनिवार्यते नववयः प्राचुर्यम् अङ्कुर्यते सौन्दर्यं परिपूर्यते जगति सा कीर्तिश्च सञ्चार्यते वैमल्यं कुमुदश्रियां हिमरुचः कान्त्यैव सन्धुक्ष्यते ज्योत्स्नारोचिरपि प्रदोषसमयं प्राप्यैव सम्पद्यते स्वच्छत्वं नवमौक्तिकस्य परमं संस्कारतो दृश्यते कामाक्ष्याः स्मितधीधितिर्विशदिमा नैसर्गिको भासते प्राकाश्यं परमेश्वरप्रणयिनी त्वन्मन्दहासश्रियः श्रीकामाक्षि मम क्षिणोतु ममता वैचक्षणीम् अक्षयां यद्भीत्येव निलीयते हिमकरः मेघोदरे सुक्तिका गर्भे मौक्तिकमण्डली च सरसी मध्ये मृणाली च सा हेरम्बे च गुहे च हर्षभरितं वात्सल्यम् अङ्कुरयत् मारद्रोहिणि पूरुषे सह भुवं प्रेमाङ्कुरं व्यञ्जयत् आनम्रेषु जनेषु पूर्णकरुणा वैदग्ध्यम् उत्तालयत् कामाक्षि स्मितमञ्जसा तव कथं कारं मया कथ्यते संक्रुद्धद्विजराजकोऽपि अविरतं कुर्वं द्विजैः सङ्गमं वाणी पद्धति दूरगोऽपि सततं तत्साहचर्यं वहन् अश्रान्तं पशुदुर्लभोऽपि कलयन् पत्यौ पशूनां रतिं श्रीकामाक्षि तव स्मिता अमृतरसस्यन्दो मयि स्पन्दताम् श्रीकामाक्षि महेश्वरे निरुपमा प्रेमाङ्कुरप्रक्रमं नित्यं यः प्रकटीकरोति सहजाम् उन्निद्रयन्माधुरीं तत्तादृक्तव मन्दहासमहिमा मातः कथं मानितां तन्मूढ्नासुरनिम्नगां च कलिकाम् इन्दोश्च तां निन्दति ये माधुर्यविहारमण्टपभुवः ये शैत्यमुद्राकराः ये वै सद्यदशा विशेषसुभगाः ते मन्दहासाङ्कुराः कामाक्ष्याः सहजं गुणत्रयम् इदं पर्यायतः कुर्वतां वाणी गुम्फनडम्बरे च हृदये कीर्तिप्ररोहे च मे कामाक्ष्या मृदुलस्मितां सुनिकरा दक्षान्तके वीक्षणे
मन्दाक्षग्रहिलाहिमद्युति मयूखाक्षे पदीक्षाङ्कुराः दाक्ष्यं पक्ष्मलयं तु माक्षिकगुड द्राक्षाभवं वाक्षु मे सूक्ष्मं मोक्षपथं निरीक्षितुमपि प्रक्षालयेयुर्मनः जात्या शीतलशीतलानि मधुराणि एतानि पूतानि ते गाङ्गानीव पयांसि देवि पटलानि अल्पस्मितज्योतिषां येन पङ्कपरम्परा मलिनताम् एकाम्रनाथप्रिये प्रज्ञानात् सुतरां मदीयधिषणां प्रक्षालयन्तु क्षणात् अश्रान्तं परतन्त्रितः पशुपतिः त्वन्मन्दहासाङ्कुरैः श्रीकामाक्षि तदीयवर्णसमता सङ्गेन शङ्कामहे इन्दुं नाकधुनीं च शेखरयते मालां च धत्तेन वै वैकुण्ठैरवकुण्ठनं च कुरुते धूलीचयैर्भास्मनैः श्रीकाञ्चीपुरदेवते मृदुवचः सौरभ्यमुद्रास्पदं प्रौढप्रेमलतानवीनकुसुमं मन्दस्मितं तावकं मन्दं कन्दलतिप्रियस्य वदन आलोके समाभाषणे श्लक्ष्णे कुड्मलतिप्ररूढपुलके च आश्लेषणे पुल्लति किं त्रयीस्रोतसमम्बिके परिणतं स्रोतश्चतुर्थं नवं पीयूषस्य समस्ततापहरणं किं वा द्वितीयं वपुः किं स्वित्त्वन्निकटं गतं मधुरिमा अभ्यासाय गव्यं पयः श्रीकाञ्चीपुरनायकप्रियतमे मन्दस्मितं तावकं भूषावक्त्रसरोरुहस्य सहजा वाचां सखी शाश्वती नीवी विभ्रमसन्ततेः पशुपतेः सौधीदृशां पारण जीवातुर्मदनश्रियः शिशिरुचेः उच्चाटनी देवता श्रीकामाक्षि गिरामभूमिमयते हासप्रभा मञ्जरी सूतिः स्वेतिमकन्दलस्य वसतिः शृङ्गारसारश्रियः पूर्तिः सूक्तिझरीरहसस्य लहरी कारुण्यपाथोनिधेः वाटी काचन कौसुमी मधुरिमा स्वाराज्यलक्ष्म्यास्तव श्रीकामाक्षि ममास्तु मङ्गलकरी हासप्रभा चातुरी जन्तूनां जनिदुःखमृत्युलहरी सन्तापनं कृन्ततः प्रौढानुग्रहपूर्णशीतलरुचः नित्योदयं बिभ्रतः श्रीकामाक्षि विसृत्वरा इव करा हासाङ्कुरास्ते हठात् आलोकेन निहन्युरन्धतमसः स्तोमस्य मे सन्ततिम् उत्तुङ्गस्तनमण्डलस्य विलसद् लावण्यलीलानटी रङ्गस्य स्फुटम् ऊर्ध्वसीमनिमुहुः प्राकास्यम् अभ्येयुषी श्रीकामाक्षि तव स्मितद्युतिततिः बिम्बोष्ठकान्त्यङ्कुरैः चित्रां विद्रुममुद्रितां वितनुते मौक्तिं वितानश्रियम् स्वाभाव्याद् तव वक्त्रम् एव ललितं सन्तोषसम्पादनं शम्भोः किं पुनरञ्चितस्मितरुचः पाण्डित्यपात्रीकृतम् अम्भोजं स्वत एव सर्वजगतां चक्षुः प्रियं भावुकं कामाक्षि स्फुरिते शरद्विकसिते कीदृग्विधं भ्राजते पुंभिर्निर्मलमानसैर्विदधते मैत्रीं दृढं निर्मलां लब्ध्वा कर्मलयं च निर्मलतरां कीर्तिं लभन्तेतरां सूक्तिं पक्ष्मलयन्ति निर्मलतमां यात्तावकाः सेवकाः तत्कामाक्षि तव स्मितस्य कलया नैर्मल्यसीमानिधेः आकर्षन्नयनानि नाकि सदसां शैत्येन संस्तम्भयन् इन्दुं किं च विमोहयन् पशुपतिं विश्वार्तिम् उच्चाटयन् हिंसन् संसृतिडम्बरं तव शिवे हासाह्वयो मान्त्रिकः श्रीकामाक्षि मदीयमानसतमो विद्वेषणे चेष्टताम्
क्षेपीयः क्षपयन्तु कल्मषभयानि अस्माकम् अल्पस्मिता ज्योतिर्मण्डलचङ्क्रमाः तव शिवे कामाक्षि रोचिष्णवः पीडाकर्मठकर्मघर्मसमय व्यापारतापा अनल श्रीपाता नवहर्षवर्षणसुधा स्रोतस्विनी सीकराः श्रीकामाक्षि तव स्मित ऐन्दवमहः पूरे परिस्फूर्जति प्रौढां वारिधि चातुरीं कलयते भक्तात्मनां प्रातिभम् दौर्गत्य प्रसरास्तमः पटलिका साधर्म्यम् आबिभ्रते सर्वं कैरव साहचर्य पदवी रीतिं विधत्ते परम् मन्दारादिषु मन्मथारि महिषी प्राकास्य रीतिं निजां कादाचित् कथया विसङ्ख्य बहुशः वैसद्यमुद्रा गुणः श्रीकामाक्षि तदीय सङ्गमकला मन्दीभवत्कौतुकः सातत्येन तव स्मिते वितनुते स्वैरासनावासनाम् इन्धाने भववीतिहोत्र विवहे कर्मौघचण्डानिल प्रौढिं न बहुलीकृते निपतितं सन्तापचिन्ताकुलं मातर्मां परिषिञ्च किञ्चित् अमलैः पीयूषवर्षैरिव श्रीकामाक्षि तव स्मितद्युतिकणैः सैसिर्यलीलाकरैः भाषाया रसनाग्रखेलनजुषः शृङ्गारमुद्रा सखी लीला जातरते सुखेन नियम स्नानायमेनात्मजे श्रीकामाक्षि सुधामयीव शिशिर श्रोतस्विनीतावकी गाढानन्दतरङ्गिता विजयते हासप्रभा चातुरी सन्तापं विरलीकरोतु सकलं कामाक्षि मच्चेतना मज्जन्ती मधुरस्मितामरधुनी कल्लोलजालेषु ते नैरन्तर्यम् उपेत्य मन्मथमरुल् लोलेषु येषु स्फुटं प्रेमेन्दुः प्रतिबिम्बितो वितनुते कौतूहलं धूर्जटेः चेतः क्षीरपयोधिमन्थरचलत् रागाख्यमन्थाचल क्षोभव्यापृतिसम्भवां जननिते मन्दस्मितश्रीसुधां स्वादम् उदीतकौतुकरसा नेत्रत्रयी साङ्करी श्रीकामाक्षि निरन्तरं परिणमति आनन्दवीचीमयी आलोके तव पञ्चसायकरिपोः उद्धाम कौतूहल प्रेङ्खन्मारुतघट्टनप्रचलितात् आनन्ददुग्धाम्बुधेः काचिद्वीचिरुदञ्चति प्रतिनवा संवित्ररोहात्मिका तां कामाक्षि कवीश्वराः स्मितमिति व्याकुर्वते सर्वदा सूक्तिः शीलयते किम् अद्रितनये मन्दस्मितात् ते मुहुः माधुर्यागमसम्प्रदायम् अथवा सूक्तेर्नु मन्दस्मितम् इत्थं कामपि गाहते मम मनः सन्देहमार्गभ्रमिं श्रीकामाक्षि न पारमार्थ्यसरणी स्फूर्तौ निधत्ते पदम् क्रीडालोलकृपासरोरुहमुखी सौधाङ्गणेभ्यः कवि श्रेणी वाक्परिपाटिका अमृतझरी सूती गृहेभ्यः शिवे निर्वाणाङ्कुरसार्वभौमपदवी सिंहासनेभ्यः तव श्रीकामाक्षि मनोज्ञमन्दहसित ज्योतिष्कणेभ्यो नमः आर्यामेव विभावयन् मनसि यः पादारविन्दं पुरः पश्यन् आरभते स्तुतिं सनियतं लब्ध्वा कटाक्षच्छविं कामाक्ष्या मृदुलस्मितां सुलहरी ज्योत्स्नावयस्यान्वितम् आरोहति अपवर्गसौधवलभीम् आनन्दवीचीमयीम् इति मन्दस्मितशतकं सम्पूर्णम्।